श्रीलक्ष्मीस्तोत्रम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे, शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते, उपमे सर्वसाध्वीनां देवीनां देवपूजिते, त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी, राशीश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका, स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठेश्च महालक्ष्मी देवदेवी सरस्वती, गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं, राशेश्वरी त्वं च वृन्दावने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने, विरजा चम्पकवने शतशृङ्गेश्च सुन्दरी। पद्मावती पद्मवने मालती वने, पद्मावती पद्मवने मालती वने, कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च, राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे। इत्युक्त्वाञ्च देवता सर्वाः मुनयो मनवस्तत्र, रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं, यः पठेत् प्रातरुत्थाय सवे सर्वं लभेत् ध्रुवम्। अभार्यो लभते भार्यां विनीतां सुश्रुतां सतीं, सुशीलां सुन्दरीं रम्यामति सुप्रियवादिनीं। पुत्रपौत्रवतीं शुद्धां कुलजा कोमलां वराम्, अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनम्। परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं, भ्रष्टराज्यो लभेद् राज्यं भ्रष्टश्रीर्लभेत् श्रियम्। अत बन्धुर्लभेद् बन्धुं धनं भ्रष्टो धनं लभेत्, कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम्। सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं, हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्प्रदम्। क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे, शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते, उपमे सर्वसाध्वीनां देवीनां देवपूजिते, त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी, राशीश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका, स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठेश्च महालक्ष्मी देवदेवी सरस्वती, गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं, राशेश्वरी त्वं च वृन्दावने वने। कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने, विरजा चम्पकवने शतशृङ्गेश्च सुन्दरी। पद्मावती पद्मवने मालती वने, पद्मावती पद्मवने मालती वने, कुन्ददन्ती कुन्दवने सुशीला केतकी वने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च, राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे।
इत्युक्त्वाञ्च देवताः सर्वाः मुनयो मनवस्ततः रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय सवे सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुश्रुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजा कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेत् श्रियम् अत बन्धुर्लभेद् बन्धुं धनं भ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्प्रदम् क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले वैकुण्ठेश्च महालक्ष्मी देवदेवी सरस्वती गंगा च तुलसी त्वं च सावित्री ब्रह्मलोकतः कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं राशे राशेश्वरी त्वं च वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गेश्च सुन्दरी पद्मावती पद्मवने मालती मालतीवने पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेः गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वाञ्च देवताः सर्वाः मुनयो मनवस्ततः रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय सवे सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुश्रुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजा कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेत् श्रियम् अत बन्धुर्लभेद् बन्धुं धनं भ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्प्रदम् क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादिपरिवर्जिते उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम् सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी राशीश्वर्यधिदेवी त्वं त्वत्कलाः सर्वयोषितः कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले
वैकुण्ठेश्च महालक्ष्मी देवदेवी सरस्वती गंगा च तुलसी त्वञ्च सावित्री ब्रह्मलोकतः कृष्णप्राणादिदेवी त्वं गोलोके राधिका स्वयं रासे रासेश्वरी त्वञ्च वृन्दावने वने कृष्णप्रिया त्वं भाण्डीरे चन्द्राचन्दनकानने विरजा चम्पकवने शतशृङ्गेश्च सुन्दरी पद्मावती पद्मवने मालती मालतीवने पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेहे गृहलक्ष्मीर्गृहे गृहे इत्युक्त्वाञ्च देवता सर्वाः मुनयो मनवस्तत्र रुरुदुर्नम्रवदनाः शुष्ककण्ठोष्ठतालुकाः इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभं यः पठेत् प्रातरुत्थाय सवे सर्वं लभेत् ध्रुवम् अभार्यो लभते भार्यां विनीतां सुश्रुतां सतीं सुशीलां सुन्दरीं रम्यामतिसुप्रियवादिनीं पुत्रपौत्रवतीं शुद्धां कुलजा कोमलां वराम् अपुत्रो लभते पुत्रं वैष्णवं चिरजीविनं परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनं भ्रष्टराज्यो लभेद्राज्यं भ्रष्टश्रीर्लभेत् श्रियम् अत बन्धुर्लभेत् बन्धुं धनं भ्रष्टो धनं लभेत् कीर्तिहीनो लभेत् कीर्तिं प्रतिष्ठां च लभेत् ध्रुवम् सर्वमङ्गलदं स्तोत्रं शोकसन्तापनाशनं हर्षानन्दकरं शाश्वतधर्ममोक्षसुहृत्प्रदम्।